ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿಪಾದಕಾಭ್ಯಾಂ ನಮಃ. 9ನೇದು ವಂದ್ಯ ವೈತಾಳಿಕ ಪದ್ಧತಿ. ಅದರ ಒಂದು ಎರಡು ಕೂಡ ಎರಡು ಸಲಿಯಾಗಿದೆ. ಸೊ ಎಲ್ಲರೂ ಒಟ್ಟಿಗೆ ಹೇಳುವಂತಹದ್ದು. ಮ್ಯೂಟ್ ಮಾಡ್ಕೊಂಡು ಹೇಳಿ, ಆಮೇಲೆ ಮುಂದಕ್ಕೆ ಹೋಗೋಣ ಶೃಂಗಾರ ಪದ್ಧತಿಗೆ. ಅಥ ವಂದ್ಯ ವೈತಾಳಿಕ ಪದ್ಧತಿ. ನಮಸ್ತೆ ಪಾದುಕೆ ಪುಂಸಾಂ ಸಂಸಾರಾರ್ಣವಸೇತವೇ ಯದಾರೋಹಸ್ಯ ವೇದಾಂತಾಃ ವಂದ್ಯ ವೈತಾಳಿಕಾ ಸ್ವಯಂ उचितमुपचरिष्यन् रङ्गनाथ प्रभाते विदिशि वसनकाद्यान् बाह्यकक्ष्यान् निरुद्धान् चरणकमलसेवा सौख्यसाम्राज्यभाजाम् प्रथमविहितभागाम् पादुकाम् आद्रियेतोः पद्माजुष्टम् भजतु चरणम् पादुकादब्धवारा प्रत्यासन्नास्तव परिजनः प्रातरास्थानयोग्याः अर्धोन्मेषादलितसुभगाम् अर्धनिद्राम् शङ्गाम् नाभीपत्नी तव नयनयोर्नाथ पश्यन्तु शोभाम् उपनमति मुहूर्तम् शेषतिसिद्धान्तसिद्धम् तदिह चरणरक्षा रङ्गनाथ त्वयैषा मृदुपदमधिरूढा मञ्जुभिश्चिन्दितैः स्वैः उपदिशतु जनानाम् उत्सवारम्भवार्ताम् रङ्गारीशं मरुद्गणस्य मकुटाद् आम्नाय वृन्दस्य वा प्रत्यानीय समर्पिता विधिमुखैः वारक्रमादागतैः वाहारोहणसंवृतं श्रमभरं सम्यक् विनेतुं क्षमा लीला सञ्चरणप्रिया स्पृशतु ते पादाम्बुजं पादुका वृत्तं क्रमेण बहुधा नियुतं विधीनाम् अर्धं द्वितीयमिदमङ्कुरितं तवाह्नः नीडोसखीभिरुपनीय निवेश्यमाना मङ्क्तुं प्रभो त्वरयते मणिपादुका त्वाम् दिव्याप्सरोभिरुपदर्शितदीपवर्गे रङ्गाधिराजसुभगे रजनीमुखेऽस्मिन् संरक्षणे चरणयोः सविलासवृत्तिः नीराजनासनमसौ नयतु स्वयं त्वाम् आसनादुचितमासनान्तरं रङ्गनाथ यदि गन्तुमीहसे सन्नतेन विधिना समर्पितां सप्रसादमधिरोहपादुकाम् परिजनवनिता विप्रेषितः प्राञ्जलिस्त्वां प्रणमति मदनोऽयं देवशुद्धान्तदासः फणिपतिशयनीयं प्रापयित्वी सलीलम् पदकमलमीयन्ते पादुका पर्युपास्ताम् इति निगमवन्दिवचसा समये गृहीतसङ्केतः अविसरति रङ्गनाथ प्रतिपदभोगाय पादुके भवति इति वन्दिवैताళिकपद्धति श्रीरङ्गनाथ दिव्यचरणारविन्दयोः समर्पयामि। श्रीरङ्गनाथ दिव्यमणिपादकाभ्यां नमः। अथ दशमः शृङ्गारपद्धति। श्रीरङ्गनाथ दिव्यमणिपादकाभ्यां नमः। शौर्य शृङ्गार चेष्टानां प्रसूतिं पादुकां भजे यामेष भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः प्रणतत्रिदशेन्द्रमौळिमाला मकरन्दार्द्रपरागपङ्किलेन अनुलिम्पति पादुके स्वयं त्वाम् अनुरूपेण पदेन रङ्गनाथः अवदात हिमांशुकानुशक्तं पदरक्षे त्वयि रङ्गिणः कदाचित् किमपि स्थितमद्वितीयमाल्यं विरडावस्थितमौक्तिकं स्मरामि असहाय गृहीत रङ्गनाथ अवरोधाङ्गणसिन्निपादुके त्वां सुदुषस्वयमर्चयन्ति दूरात् अवतंसोत्पलवासितैरपाङ्गैः निर्विश्यमानमपि नूतनसन्निवेशं कैवल्यकल्पितविभूषणकायकान्तिं कालेषु निर्विशसि रङ्गयुवानमेका शृङ्गारनित्यरसिकं मणिपादरक्षे निद्रायितस्य कमितुर्मणिपादुके त्वं पर्यङ्किका परिसरं प्रतिपद्यमाना श्वासानिलप्रचलितेन भजस्य भीक्ष्णम् नाभि सरोजरजसा नवमङ्गरागम् शयितवति रजन्यां पादुके रङ्गबन्धौ
चरणकमलपार्श्वे सादरं वर्तसे त्वं फणिपतिशयनीयादुत्थितस्य प्रभाते प्रथमनयनपादं पावनं प्राप्तुकामा ರಂಗನಾಥನ ಪಾದುಕೆಗೆ ಏನು ಭಾಗ್ಯ ನೋಡಿ. ಭಗವಂತ ಕಂಡ್ಬಿಟ್ಟಾಗ ಮೊದಲು ನೋಡೋದು ಪ್ರಥಮ ನಯನಪಾತಂ ಅಂತೆ. ಚರಣಕಮಲ ಸಂಗಾತ್ ರಂಗನಾಥಸ್ಯ ನಿತ್ಯಂ ನಿಗಮ ಪರಿಮಳತ್ವಂ ಪಾದುಕೆ ನಿರ್ವಮಂತಿ ನಿಯತಮತಿಶಯಾನ ವರ್ತಸೆ ಸಾವರೋಧಂ ಹೃದಯಮಧಿವಸಂತೀಂ ಮಾಲಿಕಾಂ ವೈಜಯಂತೀಂ उपनिषदबलाभिर्नित्यमुत्तं सनीयं किमपि जलधि कन्या हस्तसंवाहनार्थं तव तु चरणरक्षे देवि लीलारविन्दं चरणसरसिजं तच्चारुचाणूरहन्तुः अखिलान्तःपुरवारेष्वनेकवारं पदावनिस्वैरम् अनुभवति रङ्गनाथः विहारविक्रान्तसहचरीं भवति इति शृङ्गारपद्धतिः श्रीरङ्गनाथदेव चरणारविन्दौ समर्पयामि. ಶ್ರೀರಂಗನಾಥದಿವ್ಯಮಣಿಪಾಲಿಕಾಭ್ಯಾಂ ನಮಃ. ಇದು ಎರಡನೇ ಸಲ ಹೇಳುವಂತದ್ದು ಸಂಚಾರ ಪದ್ಧತಿ ಏಕಾದಶಃ. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿಪಾಲಿಕಾಭ್ಯಾಂ ನಮಃ. ಅಗ್ರತಸ್ತೆ ಗಮಿಷ್ಯಾಮಿ ವೃದ್ಧಂತಿ ಕುಶಕಂಟಕಾನ್ ಇತಿ ಸೀತಾಮಪಿ ಯದ್ವೃತ್ತಿಂ ಯೇಷ ಪ್ರಣಮಾಮಿ ತಾಂ. ಅದು स्वामी अग्रतस्ते गमिष्यामि मृत्नन्ति कुशकण्टकान् इति सीतापि यद्वृत्तिम् येष प्रणमामि ताम्. अग्रतस्ते गमिष्यामि मृत्नन्ति कुशकण्टकान् इति सीतापि यद्वृत्तिम् येष प्रणमामि ताम्. शरदशतमम्ब पादुके स्यां समयाहूत पितामहस्तुतानि. शरदं शतमम्ब पादुके स्यां समयाहूत पितामहस्तुतानि. शरदशतमम्ब पादुके अदिरे शरदशतम् अम्ब शरदशतमम्ब पादुके स्यां समयाहूत पितामहस्तुतानि. मणिमण्डपिकासुरङ्गभर्तुः त्वदधीनानि गतानि पश्यन्. मणिमण्टपिकासुरङ्गभर्तुः त्वदधीनानि गतानि पश्यन्. मणिमण्टपिकासुरङ्गभर्तुः त्वदधीनानि गतानि पश्यन्. त्वदधीनपरिक्रमो मुकुन्दः तदधीनस्तव पादुके विहारः. त्वदधीनपरिक्रमो मुकुन्दः तदधीनस्तव पादुके विहारः. त्वदधीनपरिक्रमो मुकुन्दः तदधीनस्तव पादुके विहारः. इतरेतरपारतन्त्र्यमित्थम् युवयोः सिद्धमनन्यतन्त्रभूम्नोः. इतरेतरपारतन्त्र्यमित्थम् युवयोः सिद्धमनन्यतन्त्रभूम्नोः. इतरेतरपारतन्त्र्यमित्थम् युवयोः सिद्धमनन्यतन्त्रभूम्नोः. रजसा तमसा च दुष्टसत्त्वे गहने चेदसि मामके मुकुन्दः. रजसा तमसा च दुष्टसत्त्वे गहने चेतसि मामके मुकुन्दः. रजसा तमसा च दुष्टसत्त्वे गहने चेतसि मामके मुकुन्दः. ಅದರ ಪಾಠಾಂತರ ಅಂತ ಕಾಲೇ ಚೇತಸಿ ಕಲ್ಲ ಗಹನೆ ಚೇತಸಿ. गहने चेतसि उचितं मृगया विहारमिच्छन् भवतीम् आदृत पादुके पदाभ्याम्. उचितं मृगया विहारमिच्छन् भवतीमादृत पादुके पदाभ्याम्. उचितं मृगया विहारमिच्छन् भवतीमादृत पादुके पदाभ्याम्. क्षमया जगतामपि त्रयाणाम् अवने देवि पदावनि त्वयैव. क्षमया जगतामपि त्रयाणाम् अवने देवि पदावनि त्वयैव. क्षमया जगतामपि त्रयाणाम् अवने देवि पदावनि त्वयैव. अभिगम्य तमोऽपि संश्रितानाम् अभिगन्ता भवसि स्वयं मुकुन्दः. अभिगम्य तमोऽपि संश्रितानाम् अभिगन्ता भवति स्वयं मुकुन्दः.
अभिगम्य तमोऽपि संश्रितानाम् अभिगन्ता भवति स्वयं मुकुन्दः शिरसा भवतीं ददाति कश्चित् विदृतः कोऽपि पदस्पृशा भवत्या शिरसा भवतीं दधाति कश्चित् विधृतः कोऽपि पदस्पृशा भवत्या शिरसा भवतीं दधाति कश्चित् विधृतः कोऽपि पदस्पृशा भवत्या उभयोर्मधुवैरिबाधरक्षे त्वदधीनां गतिमामनन्ति सन्तः उभयोर्मधुवैरिपादरक्षे त्वदधीनां गतिमामनन्ति सन्तः उभयोर्मधुवैरिपादरक्षे त्वदधीनां गतिमामनन्ति सन्तः स्पृशतः शिरसा पदेन च त्वां गतिमुद्दिश्य मुकुन्द पादुके द्वौ स्पृशतः शिरसा पदेन च त्वां गतिमुद्दिश्य मुकुन्द पादुके द्वौ स्पृशतः शिरसा पदेन च त्वां गतिमुद्दिश्य मुकुन्द पादुके द्वौ अवरोहति पश्चिमः पदात् स्वात् पश्चिमः पदात् स्वात् अधिरोहत्यनघस्तदेव पूर्वः अवरोहति पश्चिमः पदात् स्वात् अधिरोहत्यनघस्तदेव पूर्वः अवरोहति पश्चिमः पदात् स्वात् अधिरोहत्यनघस्तदेव पूर्वः समयेष्वपदिश्य जैत्रयात्रां विविधान्तः पुरबाहुरां व्यतीतः समयेष्वपदिश्य जैत्रयात्रां विविधान्तः पुरवागुरा व्यतीतः समयेष्वपदिश्य जैत्रयात्रां विविधान्तः पुरवागुरा व्यतीतः नियतं मणिपादुके भवत्या रमते वर्त्मनि रङ्गसार्वभौमः नियतं मणिपादुके भवत्या रमते वर्त्मनि रङ्गसार्वभौमः नियतं मणिपादुके भवत्या रमते वर्त्मनि रङ्गसार्वभौमः निजसंहननप्रसक्तलास्यं चरति त्वाम् अधिरुह्य रङ्गनाथः निजसंहननप्रसक्तलास्यं चरति त्वाम् अधिरुह्य रङ्गनाथः निजसंहननप्रसक्तलास्यं चरति त्वाम् अधिरुह्य रङ्गनाथः पदरक्षणि पावनत्वमास्तां रसिकास्वादमतः परं न विद्मः पदरक्षिणि पावनत्वमास्तां रसिकास्वादमतः परं न विद्मः पदरक्षिणि पावनत्वमास्तां रसिकास्वादमतः परं न विद्मः पदयोरनयोः परस्य पुंसः तदनुग्राह्य विहारपद्धतेर्वा पदयोरनयोः परस्य पुंसः तदनुग्राह्य विहारपद्धतेर्वा पदयोरनयोः परस्य पुंसः तदनुग्राह्य विहारपद्धतेर्वा शिरसो मणिपादुके श्रुतीनां मनसो वा मम भूषणं त्वमेका शिरसो मणिपादुके श्रुतीनां मनसो वा मम भूषणं त्वमेका शिरसो मणिपादुके श्रुतीनां मनसो वा मम भूषणं त्वमैका त्वमेका कृपैरिपादरक्षे कठिने चेतसि मामके विहर्तुम् कृपया मधुवैरिपादरक्षे कठिने चेतसि मामके विहर्तुम् कृपया मधुवैरिपादरक्षे कठिने चेतसि मामके विहर्तुम् मकुटेषु दिवौकसां विधत्ते भवती रत्नविसंस्थुलेषु योग्या मकुटेषु दिवौकसां विधत्ते भवती रत्नविसंस्थुलेषु योग्याम् मकुटेषु दिवौकसां विधत्ते भवती रत्नविसंस्थुलेषु योग्याम् चरणद्वयमर्भकस्य शौरेः शरदम्बोरुह चातुरी धुरीणम् चरणद्वयमर्भकस्य शौरेः शरदम्बोर चातुरीधुरीणम्
चरणद्वयमर्भकस्य शौरेः शरदम्भोरुह चातुरी धुरीणम् शकटासुरताडनेऽपि गुप्तं तव शक्त्या किल पादुके तदासीत्। शकटासुरताडनेऽपि गुप्तम् तव शक्त्या किल पादुके तदासीत् शकटासुरताडनेऽपि गुप्तम् तव शक्त्या किल पादुके तदासीत् उत्थस्तुषो रङ्गशयस्य शेषात् अस्थानसिंहासनमारुरुक्ष्णोः। उत्तंस्तुषो रङ्गशयस्य शेषात् आस्थानसिंहासनमारुरुक्षोः उत्तस्थुषो रङ्गशयस्य शेषात् आस्थानसिंहासनमारुरुक्षोः मध्ये निशान्तं मणिपादुके त्वाम् लीलापदन्याससखीं प्रपद्ये। मध्ये निशान्तं मणिपादुके त्वां लीलापदन्याससखीं प्रपद्ये मध्ये निशान्तं मणिपादुके त्वां लीलापदन्याससखीं प्रपद्ये प्राप्ताधिकाराः पतयः प्रजानाम् उत्तंसिताम् उत्तमपादुके त्वाम्। प्राप्ताधिकाराः पतयः प्रजानाम् उत्तंसितामुत्तमपादुके त्वाम् प्राप्ताधिकाराः पतयः प्रजानाम् उत्तंसितामुत्तमपादुके त्वाम् अङ्गेषु स्वैरविहारकाले संयोजयत्यङ्घ्रि सरोजयुग्मी। रङ्गेषु तु स्वैरविहारकाले संयोजयन्त्यङ्घ्रिसरोजयुग्मे रङ्गेषु तु स्वैरविहारकाले संयोजयन्त्यङ्घ्रिसरोजयुग्मे संयोजति अङ्घ्रि संयोजयन्ति त्वयानुबद्धाम् मणिपादरक्षे लीलागतिं रङ्गशयस्य पुंसः। त्वयानुबद्धां मणिपादरक्षे लीलागतिं रङ्गशयस्य पुंसः त्वयानुबद्धां मणिपादरक्षे लीलागतिं रङ्गशयस्य पुंसः निशामयन्तो न पुनर्भजन्ते संसारकान्तारगतागतानि। निशामयन्तो न पुनर्भजन्ते संसारकान्तारगतागतानि निशामयन्तो न पुनर्भजन्ते संसारकान्तारगतागतानि व्यूहानुपूर्वीरुचिरान् विहारान् पदक्रमेण प्रतिपद्यमानान्। व्यूहानुपूर्वीरुचिरान् विहारान् पदक्रमेण प्रतिपद्यमाना व्यूहानुपूर्वीरुचिरान् विहारान् पदक्रमेण प्रतिपद्यमाना बिभर्षि नित्यं मणिपादुके त्वं मुरद्विषो मूर्तिरिव त्रिलोकीम्। बिभर्षि नित्यं मणिपादुके त्वं मुरद्विषो मूर्तिरिव त्रिलोकीम् बिभर्षि नित्यं मणिपादुके त्वं मुरद्विषो मूर्तिरिव त्रिलोकीम् पदेषु मन्देषु महत्स्वपि त्वं नीरन्ध्रसंश्लेषवती मुरारेः। पदेषु मन्देषु महत्स्वपि त्वं नीरन्ध्रसंश्लेषवती मुरारेः पदेषु मन्देषु महत्स्वपि त्वं नीरन्ध्रसंश्लेषवती मुरारेः प्रत्यायनार्थं किल पादुके नः स्वाभाविकं दर्शयसि प्रभावम्। प्रत्यायनार्थं किल पादुके नः स्वाभाविकं दर्शयसि प्रभावम् प्रत्यायनार्थं किल पादुके नः स्वाभाविकं दर्शयसि प्रभावम् कृपाविशेषात् क्षमया समेतां प्रवर्तमानां जगतो विभूत्यै। कृपाविशेषात् क्षमया समेतां प्रवर्तमानां जगतो विभूत्यै कृपाविशेषात् क्षमया समेतां प्रवर्तमानां जगतो विभूत्यै अवैमि नित्यं मणिपादुके त्वाम् आकस्मिकीं रङ्गपतेः प्रसक्तिम्। अवैमि नित्यं मणिपादुके त्वाम् आकस्मिकीं रङ्गपतेः प्रसक्तिम्
అవైమి నిత్యం మణిపాదుకే త్వాం ఆకస్మికీం రంగపతే ప్రసక్తిం ఉపాగతానాం ఉపతాపశాంత్యై సుకామగాహాం గతిముద్వహంతి. ఉపాగతానాముపతాపశాంత్యై సుఖావగాహాం గతిముద్వహంతీం ఉపాగతానాముపతాపశాంత్యై సుఖావగాహాం గతిముద్వహంతీం పశ్యామి శౌరేః పదవాహినీం త్వాం నిమ్నేషు తుంగేషు చ నిర్విశేషాం. పశ్యామి శౌరేః పదవాహినీం త్వాం నిమ్నేషు తుంగేషు చ నిర్విశేషాం పశ్యామి శౌరేః పదవాహినీం త్వాం నిమ్నేషు తుంగేషు చ నిర్విశేషాం సహ ప్రయాతా సతతం ప్రయాణే ప్రాప్తాసనే సంశ్రితపాదపీఠా. సహ ప్రయాతా సతతం ప్రయాణే ప్రాప్తాసనే సంశ్రితపాదపీఠాం సహ ప్రయాతా సతతం ప్రయాణే ప్రాప్తాసనే సంశ్రితపాదపీఠాం ఆలంఘనీయా సహజేన భూమ్నా ఛాయేవ శౌరేర్మణిపాదుకే త్వం. అలంఘనీయా సహజేన భూమ్నా ఛాయైవ శౌరేర్మణిపాదుకే త్వం అలంఘనీయా సహజేన భూమ్నా ఛాయేవ శౌరేర్మణిపాదుకే త్వం పదస్పృశా రంగపతిర్భవత్యా విచక్రమే విశ్వమిదం క్షణేన. పదస్పృశా రంగపతిర్భవత్యా విచక్రమే విశ్వమిదం క్షణేన పదస్పృశా రంగపతిర్భవత్యా విచక్రమే విశ్వమిదం క్షణేన తదస్య మన్యే మణిపాదరక్షే త్వయైవ విఖ్యాతమురుక్రమత్వం. తదస్య మన్యే మణిపాదరక్షే త్వయైవ విఖ్యాతమురుక్రమత్వం తదస్య మన్యే మణిపాదరక్షే త్వయైవ విఖ్యాతమురుక్రమత్వం సంచారయంతి పదమన్వతిష్ట సహాయకృత్యం మణిపాదరక్షే. సంచారయంతి పదమన్వతిష్ఠః సహాయకృత్యం మణిపాదరక్షే సంచారయంతి పదమన్వతిష్ఠః సహాయకృత్యం మణిపాదరక్షే మాతస్త్వమేకా మనువంశగోప్తుః గోపాయితో గౌతమధర్మధారాన్. మాతస్త్వమేకా మనువంశగోప్తుః గోపాయతో గౌతమధర్మదారాన్ మాతస్త్వమేకా మనువంశగోప్తుః గోపాయతో గౌతమధర్మదారాన్ తత్వస్త్రివిష్టపచరాన సపత్నయిష్యన్ ఆరుహ్యతార్క్ష్యమవరుహ్య చ తత్క్షణేన. త్వత్తస్త్రివిష్టపచరాన సపత్నయిష్యన్ ఆర్హ్యతాఖ్యమవరుహ్య చ తత్క్షణేన త్వత్తస్త్రివిష్టపచరాన సపత్నయిష్యన్ ఆరుహ్యతాఖ్యమవరుహ్య చ తత్క్షణేన శుద్ధాంతభూమిషు పునర్మణిపాదరక్షే విశ్రామ్యతి త్వయి విహారవశేన శౌరిః. శుద్ధాంతభూమిషు పునర్మణిపాదరక్షే విశ్రామ్యతి త్వయి విహారవశేన శౌరిః శుద్ధాంతభూమిషు పునర్మణిపాదరక్షే విశ్రామ్యతి త్వయి విహారవశేన శౌరిః విక్రమ్య భూమిమఖిలాం బలినా ప్రదిష్టాం దేవే పదావని దివం పరిమాతు కామే. విక్రమ్య భూమిమఖిలాం బలినా ప్రదిష్టాం దేవే పదావని దివం పరిమాతు కామే విక్రమ్య భూమిమఖిలాం బలినా ప్రదిష్టాం దేవే పదావని దివం పరిమాతు కామే ఆసీదతో దినకరస్య కరోపతాపాత్ సంరక్షితుం పద సరోజముపర్యభూస్త్వం. ఆసీదతో దినకరస్య కరోపతాపాత్ సంరక్షితుం పద సరోజముపర్యభూస్త్వం ఆసీదతో దినకరస్య కరోపతాపాత్ సంరక్షితుం పద సరోజముపర్యభూస్త్వం త్వత్సంగమాన్నను సగద్విధి సంప్రయుక్తా శుద్ధిం పరమధి జగామ శివత్వహేతుం.
त्वत्सङ्गमान्ननु सकृद्विधि सम्प्रयुक्ता शुद्धिं परामभिजगाम शिवत्वहेतुम् त्वत्सङ्गमान्ननु सकृद्विधि सम्प्रयुक्ता शुद्धिं पराम् अभिजगाम शिवत्वहेतुम् रङ्गादिराज पदरक्षिणी कीदृशी सा गङ्गा भवदीय गतागतेन रङ्गाधिराजपदरक्षिणि कीदृशी सा गङ्गा बभूव भवदीयगतागतेन रङ्गाधिराजपदरक्षिणि कीदृशी सा गङ्गा बभूव भवदीयगतागतेन वृद्धिं गवां जनयितुं भजता विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः वृद्धिं गवां जनयितुं भजता विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः वृद्धिं गवां जनयितुं भजता विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः सञ्चारतस्तव सदा मणिपादरक्षे बृन्दावनं सपदि नन्दनतुल्यमासीत् सञ्चारतस्तव तदा मणिपादरक्षे बृन्दावनं सपदि नन्दनतुल्यमासीत् सञ्चारतस्तव तदा मणिपादरक्षे बृन्दावनं सपदि नन्दनतुल्यमासीत् मातस्त्रयीमयतया चरणप्रमाणे द्वे विक्रमेषु विविधेषु सहायभूते मातस्त्रयीमयतया चरणप्रमाणे द्वे विक्रमेषु विविधेषु सहायभूते मातस्त्रयीमयतया चरणप्रमाणे द्वे विक्रमेषु विविधेषु सहायभूते नाथस्य साधु परिरक्षणकर्मणि त्वं दुष्कृद्विनाशनदशासु विहङ्गराजः नाथस्य साधु परिरक्षणकर्मणि त्वं दुष्कृद्विनाशनदशासु विहङ्गराजः नाथस्य साधु परिरक्षणकर्मणि त्वं दुष्कृद्विनाशनदशासु विहङ्गराजः पादावनि क्वचन विक्रमणे भुजानां पञ्चायुधीकरगुहैर्भजते विकल्पम् पादावनि क्वचन विक्रमणे भुजानां पञ्चायुधीकररुहैर्भजते विकल्पम् पादावनि क्वचन विक्रमणे भुजानां पञ्चायुधीकररुहैर्भजते विकल्पम् नित्यं त्वमेव नियता पदयोर्मुरारेः तेनासि नूनमविकल्पसमाधियोग्या नित्यं त्वमेव नियता पदयोर्मुरारेः तेनासि नूनमविकल्पसमाधियोग्या नित्यं त्वमेव नियता पदयोर्मुरारेः तेनासि नूनमविकल्पसमाधियोग्या अक्षेत्रविद्धिरधिगन्तुमशक्यवृत्तिः मातस्त्वया निरवधिर्निधिरप्रमेयः क्षेत्रविद्धिरधिगन्तुमशक्यवृत्तिः मातस्त्वया निरवधिर्निधिरप्रमेयः अक्षेत्रविद्धिरधिगन्तुमशक्यवृत्तिः मातस्त्वया निरवधिर्निधिरप्रमेयः प्रत्यान्तरेषु चरणावनिरङ्गसङ्गी वात्सल्यनिघ्नमनसा जनसात्कृतोऽसौ रथ्यान्तरेषु चरणावनिरङ्गसङ्गी वात्सल्यनिग्रहमनसा जनसात्कृतोऽसौ रथ्यान्तरेषु चरणावनिरङ्गसङ्गी वात्सल्यनिग्रहमनसा जनसात्कृतोऽसौ सम्पद्यते समुचितं क्रममाश्रयन्त्या सद्वर्त्मना भगवतोऽपि गतिर्भवत्या सम्पद्यते समुचितं क्रममाश्रयन्त्या सद्वर्त्मना भगवतोऽपि गतिर्भवत्या ईष्टे सम्पद्यते समुचितं क्रममाश्रयन्त्या सद्वर्त्मना भगवतोऽपि गतिर्भवत्या ईष्टे पदावनि पुनः क इवेतरेषां व्यावर्तनस्य विषमादपथप्रचारात् ईष्टे पदावनि पुनः कैवैतरेषां व्यावर्तनस्य विषमादपथ प्रचारात् ईष्टे पदावनि पुनः क इवेतरेषां
ವ್ಯಾವರ್ತನಸ್ಯ ವಿಷಮಾದಪಥ ಪ್ರಚಾರಾತ್. 290ನೇ ಶ್ಲೋಕ ಆಯ್ತು. ಮುಂದಕ್ಕೆ ಹೊಸದಾಗಿ ಹೇಳುವಂತದ್ದು ಅರ್ಧ ಸೆಂಟೆನ್ಸ್ ಹೇಳೋಣ. ರಂಗೇಶ್ವರೇಣ ಸಹ ಲಾಸ್ಯ ವಿಶೇಷ ಭಾಜಃ. ರಂಗೇಶ್ವರೇಣ ಸಹ ಲಾಸ್ಯ ವಿಶೇಷ ಭಾಜಃ. ರಂಗೇಶ್ವರೇಣ ಸಹ ಲಾಸ್ಯ ವಿಶೇಷ ಭಾಜಃ. ಲೀಲೋಚಿತೇಷು ತವ ರತ್ನಶಿಲಾತಲೇಷು. ಲೀಲೋಚಿತೇಷು ತವ ರತ್ನಶಿಲಾತಲೇಷು. ಲೀಲೋಚಿತೇಷು ತವ ರತ್ನಶಿಲಾತಲೇಷು. ಮಧ್ಯೆ ಸ್ಥಿತಾನಿ ಕತಿಚಿನ್ಮಣಿಪಾದರಕ್ಷೆ. ಮಧ್ಯೆ ಸ್ಥಿತಾನಿ ಕತಿಚಿನ್ಮಣಿಪಾದರಕ್ಷೆ. ಮಧ್ಯೆ ಸ್ಥಿತಾನಿ ಕತಿಚಿನ್ಮಣಿಪಾದರಕ್ಷೆ. ಸಭ್ಯಾನ್ ವಿಶೇಷಮನುಯೋಕ್ತುಮಿತಿ ಪ್ರತೀಮಃ. ಸಭ್ಯಾನ್ ವಿಶೇಷಮನುಯೋಕ್ತುಮಿತಿ ಪ್ರತೀಮಾ. ಸಭ್ಯಾನ್ ವಿಶೇಷಮನುಯೋಕ್ತುಮಿತಿ ಪ್ರತೀಮಃ. ನಿತ್ಯಂ ಪದಾವನಿ ನಿವೇಶ್ಯ ಪದಂ ಭವತ್ಯಾಂ. ನಿತ್ಯಂ ಪದಾವನಿ ನಿವೇಶ್ಯ ಪದಂ ಭವತ್ಯಾಂ. ನಿತ್ಯಂ ಪದಾವನಿ ನಿವೇಶ್ಯ ಪದಂ ಭವತ್ಯಾಂ. ನಿಷ್ಪಂದ ಕಲ್ಪ ಪರಿಮೇಯ ಪರಿಚ್ಛದಾನಿ. ನಿಷ್ಪಂದ ಕಲ್ಪ ಪರಿಮೇಯ ಪರಿಚ್ಛದಾನಿ. ನಿಷ್ಪಂದ ಕಲ್ಪ ಪರಿಮೇಯ ಪರಿಚ್ಛದಾನಿ. ಶೃಂಗಾರ ಶೀತಲತರಾಣಿ ಭವಂತಿ ಕಾಲೇ. ಶೃಂಗಾರ ಶೀತಲತರಾಣಿ ಭವಂತಿ ಕಾಲೇ. ಶೃಂಗಾರ ಶೀತಲತರಾಣಿ ಭವಂತಿ ಕಾಲೇ. ರಂಗೇಶ್ವರಸ್ಯ ಲಲಿತಾನಿ ಗತಾಗತಾನಿ. ರಂಗೇಶ್ವರಸ್ಯ ಲಲಿತಾನಿ ಗತಾಗತಾನಿ. ರಂಗೇಶ್ವರಸ್ಯ ಲಲಿತಾನಿ ಗತಾಗತಾನಿ. ಭೋಗಾರ್ಚನಾನಿ ಕೃತಿಭಿಃ ಪರಿಕಲ್ಪಿತಾನಿ. ಭೋಗಾರ್ಚನಾನಿ ಕೃತಿಭಿಃ ಪರಿಕಲ್ಪಿತಾನಿ. ಭೋಗಾರ್ಚನಾನಿ ಕೃತಿಭಿಃ ಪರಿಕಲ್ಪಿತಾನಿ. ಪ್ರೀತ್ಯೈವ ರಂಗನೃಪತಿಃ ಪ್ರತಿಪದ್ಯಮಾನಃ. ಪ್ರೀತ್ಯೈವ ರಂಗನೃಪತಿಃ ಪ್ರತಿಪದ್ಯಮಾನಃ. ಪ್ರೀತ್ಯೈವ ರಂಗನೃಪತಿಃ ಪ್ರತಿಪದ್ಯಮಾನಃ. ಪಶ್ಯತ್ಸು ನಿತ್ಯಮಿತರೇಷು ಪರಿಚ್ಛದೇಷು. ಪಶ್ಯತ್ಸು ನಿತ್ಯಮಿತರೇಷು ಪರಿಚ್ಛದೇಷು. ಪಶ್ಯತ್ಸು ನಿತ್ಯಮಿತರೇಷು ಪರಿಚ್ಛದೇಷು. ಪ್ರತ್ಯಾಸನಂ ಭಜತಿ ಕಾಂಚನ ಪಾದುಕೆ ತ್ವಾಂ. ಪ್ರತ್ಯಾಸನಂ ಭಜತಿ ಕಾಂಚನ ಪಾದುಕೆ ತ್ವಾಂ. ಪ್ರತ್ಯಾಸನಂ ಭಜತಿ ಕಾಂಚನ ಪಾದುಕೆ ತ್ವಾಂ. ಅಂತಸ್ತೃತೀಯ ನಯನೈಃ ಸ್ವಯಮುತ್ತಮಾಂಗೈಃ. ಅಂತಸ್ತೃತೀಯನಯನೈಃ ಸ್ವಯಮುತ್ತಮಾಂಗೈಃ. ಅಂತಸ್ತೃತೀಯನಯನೈಃ ಸ್ವಯಮುತ್ತಮಾಂಗೈಃ. ಆವಿರ್ಭವಿಷ್ಯದತಿರಿಕ್ತಮುಖಾಂಬುಜೈರ್ವಾ. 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 ನ್ಯಸ್ಯಂತಿ ರಂಗರಸಿಕಸ್ಯ ವಿಹಾರಕಾಲೇ. ನ್ಯಸ್ಯಂತಿ ರಂಗರಸಿಕಸ್ಯ ವಿಹಾರಕಾಲೇ. ನ್ಯಸ್ಯಂತಿ ರಂಗರಸಿಕಸ್ಯ ವಿಹಾರಕಾಲೇ. ವಾರಕ್ರಮೇಣ ಕೃತಿನೋ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ವಾರಕ್ರಮೇಣ ಕೃತಿನೋ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ವಾರಕ್ರಮೇಣ ಕೃತಿನೋ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ರಂಗೇಶ್ವರೇ ಸಮಧಿರೂಢ ವಿಹಂಗರಾಜೇ. ರಂಗೇಶ್ವರೇ ಸಮಧಿರೂಢ ವಿಹಂಗರಾಜೇ. ರಂಗೇಶ್ವರೇ ಸಮಧಿರೂಢ ವಿಹಂಗರಾಜೇ. ಮಾತಂಗರಾಜ ವಿಧೃತಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ಮಾತಂಗರಾಜ ವಿಧೃತಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ಮಾತಂಗರಾಜ ವಿಧೃತಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ಅನ್ವಾಸತೆ ವಿಧೃತ ಚಾರುಸಿತಾತ ಪತ್ರಾಃ. ಅನ್ವಾಸತೆ ವಿಧೃತ ಚಾರುಸಿತಾತ ಪತ್ರಾಃ. ಅನ್ವಾಸತೆ ವಿಧೃತ ಚಾರುಸಿತಾತ ಪತ್ರಾಃ. ಸಿತಾತ ಪತ್ರಾಃ ಪಾಕ್ರಾವತಿದ್ರೆ ತೆಗಿರಿ. ಸ್ವರ್ಗೌಕಸಃ ಸುಭಗ ಚಾಮರ ಲೋಲಹಸ್ತಾಃ. ಸ್ವರ್ಗೌಕಸಃ ಸುಭಗ ಚಾಮರ ಲೋಲಹಸ್ತಾಃ. ಸ್ವರ್ಗೌಕಸಃ ಸುಭಗ ಚಾಮರ ಲೋಲಹಸ್ತಾಃ. ವಿಷ್ಣೋಃ ಪದಂ ಗತಿವಶಾದಪರಿತ್ಯಜಂತೀಂ. ವಿಷ್ಣೋಃ ಪದಂ ಗತಿವಶಾದಪರಿತ್ಯಜಂತೀಂ. ವಿಷ್ಣೋಃ ಪದಂ ಗತಿವಶಾದಪರಿತ್ಯಜಂತೀಂ.
लोकेषु नित्यविषमेषु समप्रचाराम् लोकेषु नित्यविषमेषु समप्रचाराम् लोकेषु नित्यविषमेषु समप्रचाराम् अन्वेतुमर्हति धृताम् अखिलैः सुरेन्द्रैः अन्वेतुमर्हति धृतामखिलैः सुरेन्द्रैः अन्वेतुमर्हति धृतामखिलैः सुरेन्द्रैः गङ्गा कथं नु गरुडध्वज पादुके त्वाम् गङ्गा कथं नु गरुडध्वज पादुके त्वाम् गङ्गा कथं नु गरुडध्वज पादुके त्वाम् भिक्षामपेक्ष्य धनुजेन्द्रगृहं प्रयातुः भिक्षामपेक्ष्य धनुजेन्द्रगृहं प्रयातुः भिक्षामपेक्ष्य धनुजेन्द्रगृहं प्रयातुः गुप्त्यै गवां विहरतो वहतश्च दूत्यम् गुप्त्यै गवां विहरतो वहतश्च दूत्यम् गुप्त्यै गवां विहरतो वहतश्च दूत्यम् तत्तादृशानि चरणावनिरङ्गभर्तुः तत्तादृशानि चरणावनिरङ्गभर्तुः तत्तादृशानि चरणावनिरङ्गभर्तुः त्वत्सङ्गमेन सुभगानि विचेष्टितानि त्वत्सङ्गमेन सुभगानि विचेष्टितानि त्वत्सङ्गमेन सुभगानि विचेष्टितानि निर्व्यज्यमाननवताललयप्रथिम्ना निर्व्यज्यमान नवताललय प्रथिम्ना निर्व्यज्यमान नवताललय प्रथिम्ना निर्यन्त्रणेन निजसञ्चरणक्रमेण निर्यन्त्रणेन निज सञ्चरण क्रमेण निर्यन्त्रणेन निज सञ्चरण क्रमेण मृद्नासि रङ्गनृपतेर्मणिपादुके त्वम् मृद्नासि रङ्गनृपतेर्मणिपादुके त्वम् मृद्नासि रङ्गनृपतेर्मणिपादुके त्वम् दुःखात्मकान् प्रणमतां दुरितप्ररोहान् दुःखात्मकान् प्रणमतां दुरित प्ररोहान् दुःखात्मकान् प्रणमतां दुरित प्ररोहान् नित्यं य एव जगतो मणिपादरक्षे नित्यं य एव जगतो मणिपादरक्षे नित्यं य एव जगतो मणिपादरक्षे सत्ता स्थितिप्रयतनेषु परं निदानम् सत्ता स्थिति प्रयतनेषु परं निदानम् सत्ता स्थिति प्रयतनेषु परं निदानम् सोऽपि स्वतन्त्रचरितस्त्वदधीनवृत्तिः सोऽपि स्वतन्त्रचरितस्त्वदधीनवृत्तिः सोऽपि स्वतन्त्रचरितस्त्वदधीनवृत्तिः का वा कथा तदितरेषु मितं पचेषु का वा कथा तदितरेषु मितं पचेषु का वा कथा तदितरेषु मितं पचेषु निर्विष्टनागशयनेन परेण पुंसा निर्विष्टनागशयनेन परेण पुंसा निर्विष्टनागशयनेन परेण पुंसा न्यस्ते पदे त्वयि पदावनि लोकहेतोः न्यस्ते पदे त्वयि पदावनि लोकहेतोः न्यस्ते पदे त्वयि पदावनि लोकहेतोः स्वर्गौकसां त्वदनुधावन तत्पराणाम् स्वर्गौकसां त्वदनुधावन तत्पराणाम् स्वर्गौकसां त्वदनुधावन तत्पराणाम् सद्यः पदानि विपदामपदं भवन्ति सद्यः पदानि विपदामपदं भवन्ति सद्यः पदानि विपदामपदं भवन्ति शरदुपगमकाले सन्त्यजन्योगनिद्राम् शरदुपगमकाले सन्त्यजन्योगनिद्राम् शरदुपगमकाले सन्त्यजन्योगनिद्राम् शरणमुपगतानां प्राणहेतोः प्रयास्यन् शरणमुपगतानां प्राणहेतोः प्रयास्यन् शरणमुपगतानां प्राणहेतोः प्रयास्यन् जलधि दुहितुरङ्कान् मन्दमादाय देवी
जलधि दुहितुरङ्कान् मन्दमादाय देवी जलधि दुहितुरङ्कान् मन्दमादाय देवी त्वयि खलु निदधाति स्वं पदं रङ्गनाथः त्वयि खलु निदधाति स्वं पदं रङ्गनाथः त्वयि खलु निदधाति स्वं पदं रङ्गनाथः स्पृशसि पदसरोजं पादुके निर्विघातम् स्पृशति पदसरोजं पादुके निर्विघातम् स्पृशसि पदसरोजं पादुके निर्विघातम् प्रविशसि च समस्तां देवी शुद्धान्तकक्ष्याम् प्रविशसि च समस्तां देवि शुद्धान्तकक्ष्याम् प्रविशसि च समस्तां देवि शुद्धान्तकक्ष्याम् अपरमपि मुरारेः पूर्वमावीरकन्यासु अपरमपि मुरारेः पूर्वमाभीरकन्यासु अपरमपि मुरारेः पूर्वमाभीरकन्यासु अभिसरणविधीनाम् अग्रिमा साक्षिणी त्वम् अभिसरणविधीनामग्रिमा साक्षिणी त्वम् अभिसरणविधीनामग्रिमा साक्षिणी त्वम् प्रतिभवनमनन्ये पादुके त्वत्प्रभावात् प्रतिभवनमनन्ये पादुके त्वत्प्रभावात् प्रतिभवनमनन्ये पादुके त्वत्प्रभावात् विविधवपुषि देवे विभ्रमद्योतकाले विविधवपुषि देवे विभ्रमद्यूतकाले विविधवपुषि देवे विभ्रमद्यूतकाले अभिलषितसपत्नी गेहयात्रा विघातम् अभिलषितसपत्नी गेहयात्रा विघातम् अभिलषितसपत्नी गेहयात्रा विघातम् ग्लहयसि रहसि त्वां षोडशस्त्रीसहस्रम् लहयसि रहसि त्वां षोडशस्त्रीसहस्रम् लहयसि रहसि त्वां षोडशस्त्रीसहस्रम् ಕೃಷ್ಣನಿಗೆ ಷೋಡಶ ಸ್ತ್ರೀಗಳು 16,108 ಪತ್ನಿಯರು. ಇಲ್ಲಿ ಇವರು ಪಗಡೆ ಆಟ ಆಡ್ಬಿಟ್ಟು ಕೃಷ್ಣನ್ಗೆ ನೀ ಸೋತ್ರೆ ನಿನ್ ಪಾದಕ್ಕೆ ನಮಗ್ ಕೊಡ್ಬೇಕು ಅಂತ ಅವನ್ ಪಾದಕ್ಕೆ ಇಲ್ಲದೆ ಹೊರಗಡೆ ಹೋಗ್ತಿರ್ಲಿಲ್ವಂತೆ. ಯಾವ ರೀತಿಯ ಕಲ್ಪನೆಗಳು ಇದು ನೋಡಿ. 16,000 ರೂಪಾಯಿ ಒಂದೊಂದು ಮನೆಯಲ್ಲವನು ಭಗವಂತ ಇರ್ತಿದ್ದ ಅಂತ. ಸ್ವಪಾದಿಕೆಗಳು ಅಷ್ಟು. ತಟಭುವಿ ಯಮುನಾಯಾಶ್ಚನ್ನ ವೃತ್ತೌ ಮುಕುಂದೇ तटभुवि यमुनायाश्चन्न वृत्तौ मुकुन्दे तटभुवि यमुनायाश्चन्न वृत्तौ मुकुन्दे मुहुरधिगमहेतो मुह्यतां यौवतानाम् मुहुरधिगमहेतोर्मुह्यतां यौवतानाम् मुहुरधिगमहेतोर्मुह्यतां यौवतानाम् शमयितुम् अलमासीत् शङ्खचक्रादिचिह्ना शमयितुमलमासीत् शङ्खचक्रादिचिह्नः शमयितुमलमासीत् शङ्खचक्रादिचिह्नः प्रतिपदविचिकित्सां पादुके पद्धतिस्ते प्रतिपदविचिकित्सां पादुके पद्धतिस्ते प्रतिपदविचिकित्सां पादुके पद्धतिस्ते अधिगतबहुशाखान् मञ्जुवाचः शुकादीन् अधिगतबहुशाखान् मञ्जुवाचः शुकादीन् अधिगतबहुशाखान् मञ्जुवाचः शुकादीन् सरसिजनिलयायाः प्रीतये सङ्ग्रहीतुम् सरसिजनिलयायाः प्रीतये सङ्ग्रहीतुम् सरसिजनिलयायाः प्रीतये सङ्ग्रहीतुम् प्रकटितगुणजालं पादुके रङ्गबन्धोः प्रकटितगुणजालं पादुके रङ्गबन्धोः प्रकटितगुणजालं पादुके रङ्गबन्धोः उपनिषदटवीषु क्रीडितं त्वत्सनाथम् उपनिषदटवीषु क्रीडितं त्वत्सनाथम् उपनिषदटवीषु क्रीडितं त्वत्सनाथम् मुनिपरिषदि गीतं गौतमी रक्षणन्ते मुनिपरिषदि गीतं गौतमी रक्षणन्ते मुनिपरिषदि गीतं गौतमी रक्षणन्ते
मुहुरनुकलयन्तो मञ्जुवाचः शकुन्ताः मुहुरनुकलयन्तो मञ्जुवाचः शकुन्ताः मुहुरनुकलयन्तो मञ्जुवाचः शकुन्ताः उषसि निजकुलायादुत्थिता दण्डकेषु उषसि उत्थिता दण्डकेषु उषसि निजकुलायादुत्थिता दण्डकेषु स्वयमपि पदरक्षे स्वैरमां व्रीडयन्ती स्वयमपि पदरक्षे स्वैरमां रेडयन्ति स्वयमपि पदरक्षे स्वैरमां रेडयन्ति यमनियमविशुद्धैः यं न पश्यन्ति चित्तैः यमनियमविशुद्धैर्यं न पश्यन्ति चित्तैः यमनियमविशुद्धैर्यं न पश्यन्ति चित्तैः श्रुतिषु चुडकमात्रं दृश्यते यस्य भूमा श्रुतिषु चुलकमात्रं दृश्यते यस्य भूमा श्रुतिषु चुलकमात्रं दृश्यते यस्य भूमा सुलभनिखिलभावं मांसदृष्टेर्जनस्य सुलभनिखिलभावं मांसदृष्टेर्जनस्य सुलभनिखिलभावं मांसदृष्टेर्जनस्य स्वयमुपहरसि त्वं पादुके तं पुमांसम् स्वयमुपहरसि त्वं पादुके तं पुमांसम् स्वयमुपहरिसि त्वं पादुके तं पुमांसम् विधिमिव निधिमिव इदो विधि विधि अल्ल निधिमिव निरपायं त्वामनादृत्य मोहात् निधिमिव निरपायं त्वामनादृत्य मोहात् निधिमिव निरपायं त्वामनादृत्य मोहात् अहमिव मम दोषं भावयन् क्षुद्रमर्थम् अहमिव मम दोषं भावयन् क्षुद्रमर्थम् अहमिव मम दोषं भावयन् क्षुद्रमर्थम् मयि सति करुणायाः पूर्णपात्रे त्वया किम् मयि सति करुणायाः पूर्णपात्रे त्वया किम् मयि सति करुणायाः पूर्णपात्रे त्वया किम् परमुपगमनीयः पादुके रङ्गनाथः परमुपगमनीयः पादुके रङ्गनाथः परमुपगमनीयः पादुके रङ्गनाथः कमपि कनकसिन्धोः सैकते सञ्चरन्तम् कमपि कनकसिन्धोः सैकते सञ्चरन्तम् कमपि कनकसिन्धोः सैकते सञ्चरन्तम् कलशजलधिकन्या मेदिनी दत्तहस्तम् कलशजलधिकन्या मेदिनी दत्तास्तम् कलशजलधिकन्या मेदिनी दत्तास्तम् अनिशमनुभवेयं पादुके त्वय्यधीनम् अनिशमनुभवेयं पादुके त्वय्यधीनम् अनिशमनुभवेयं पादुके त्वय्यधीनम् सुचरितपरिपाकं सूरिभिः सेवनीयम् सुचरितपरिपाकं सूरिभिः सेवनीयम् सुचरितपरिपाकं सूरिभिः सेवनीयम् परिसरमुपयाता पादुके पश्य मातः परिसरमुपयाता पादुके पश्य मातः परिसरमुपयाता पादुके पश्य मातः करणविलयखेदात् कान्दिशीके विवेके करणनिलय खेदात् कान्दिसीके निवेके करणविलयखेदात् कान्दिशीके विवेके ఇప్పుడు ఏ சொல்ற సెకండ్ నిజా కొంచెం ఇంతగా శ్రమ ఆచిన కొంచెం తీర్థ సడంగా స్పీచ್ ಥೆರಪಿಸ್ಟ್ ಕಿಂತ ಕಲ್ತಿದ್ದಾನೆ ಸರಿ ಸರಿ ಗಣಪಾಠ ಪರವಾಗಿಲ್ಲ ಆರ್ದು ಪುರುಷಮುಪನಯಂತಿ ಉಪನಯಂತಿ ಪುಂಡರೀಕಾಕ್ಷಮಗ್ರೆ పురుషముపనయంతి పుండరీకాక్షమగ్రే పురుషముపనయంతి పుండరీకాక్షమగ్రే పునరుదర నివాస క్లేశ విచ్ఛేదనం నః పునరుదర నివాస క్లేశ విచ్ఛేదనం నః పునరుదర నివాస క్లేశ విచ్ఛేదనం నః
सा मे भूयात् सपदि भवती पादुके तापशान्त्यै ता मे भूयात् सपति भवति पादुके तापशान्त्यै सा मे भूयात् सपदि भवती पादुके तापशान्त्यै यामारूढो दिवमिव शुभैः सेव्यमानो मरुद्भिः यामारूढो दिवमिव शुभैः सेव्यमानो मरुद्भिः यामारूढो दिवमिव शुभैः सेव्यमानो मरुद्भिः सौदामिन्या सह कमलया सख्यजा वृद्धिहेतुः सौदामिन्या सह कमलया सह्यजा वृद्धिहेतुः सौदामिन्या सह कमलया सह्यजा वृद्धिहेतुः काले काले चरति करुणा वार्षुकः कृष्णमेघः काले काले चरति करुणा वर्षुकः कृष्णमेघः काले काले चरति करुणा वार्षुकः कृष्णमेघः काले सत्य काले चरति करुणा वार्षुकः कृष्णमेघः सत्याल्लोकात् सकलमहितात् स्थानतो वा रघूणाम् सत्याल्लोकात् सकलमहितात् स्थानतो वा रघूणाम् सत्याल्लोकात् सकलमहितात् स्थानतो वा रघूणाम् शङ्के मातः समधिकगुणं सैकतं सत्यजायाः शङ्के मातः समधिकगुणं सैकतं सह्यजायाः शङ्के मातः समधिकगुणं सैकतं सख्यजायाः पूर्वं चिरपरिचितं पादुके यत्यजन्त्या पूर्वं चिरपरिचितं पादुके यत्यजन्त्या पूर्वं चिरपरिचितं पादुके यत्यजन्त्या नीतो नातस्तदिदमितरन्नीयते न त्वयासौ नीतो नाथस्तदिदमितरन्नीयते न त्वयासौ नीतो नाथस्त्वदिदमितरन्नीयते न त्वयासौ अग्रे देवि त्वयि सुमनसामग्रिमैरन्तरङ्गैः अग्रे देवी त्वयि सुमनसामग्रिमैरन्तरङ्गैः अग्रे देवि त्वयि सुमनसामग्रिमैरन्तरङ्गैः विन्यस्ताया विनयगरिमा वर्जिता धुत्तमङ्गात् विन्यस्तायां विनयगरिमा वर्जितादुत्तमाङ्गात् विन्यस्तायां विनयगरिमा वर्जितादुत्तमाङ्गात् दत्ते पादं दरमुखलितं त्वत्प्रभावातिशङ्की दत्ते पादं दरमुकुलितं त्वत्प्रभावातिशङ्की दत्ते पादं दरमुकुलितं त्वत्प्रभावातिशङ्की देवश्रीमान् दनुजमतनो जैत्रयात्रास्मनन्यः देवश्रीमान् दनुजमथनो जैत्रयात्रा स्वनन्यः देवश्रीमान् दनुजमथनो जैत्रयात्रा स्वनन्यः पौरोदन्तान् परिकलयितुं पादुके सञ्चरिष्णोः पौरोदन्तान् परिकलयितुं पादुके सञ्चरिष्णोः पौरोदन्ता परिकलयितुं पादुके सञ्चरिष्णोः व्यक्ता व्यक्ता वशिकविशिखा भर्तिनी रङ्गभर्तुः व्यक्ता व्यक्ता वसिकविशिखा वर्तिनी रङ्गभर्तुः व्यक्ता व्यक्ता विशिखा वर्तनी रङ्गभर्तुः वेलातीतश्रुतिपरिमळैर्व्यक्तिमभ्येति काल्ये वेलातीतश्रुतिपरिमलैर्व्यक्तिमभ्येति काल्ये वेलातीत श्रुतिपरिमळैर्व्यक्तिमभ्येति काल्ये
विन्यासैस्ते विबुधपरिषन्मौलिविन्यासदृश्यैः विन्यासैस्ते दृश्यैः विन्यासैस्ते विबुधपरिषन्मौलिविन्यासदृश्यैः आसंस्कारात् द्विजपरिषदा नित्यमभ्यस्यमाना आसंस्कारात् द्विजपरिषदा नित्यमभ्यस्यमाना आसंस्काराद्विजपरिषदा नित्यमभ्यस्यमानः श्रेयो हेतुः शिरसि जगतस्थायिनी स्वेन भुम्ना श्रेयो हेतुः शिरसि जगतस्थायिनी स्वेन भूम्ना श्रेयो हेतुः शिरसि जगतस्थायिनी स्वेन भूम्ना रङ्गाधीशे स्वयमुदयिनि क्षेप्तुमन्धन्तमिस्रम् रङ्गाधीशे स्वयमुदयिनी केप्तुमन्थं तमिश्रम् रङ्गाधीशे स्वयमुदयिनि क्षेप्तुमन्धं तमिस्रम् गायत्रीव त्रिचतुरपदा गण्यसे पादुके त्वम् गायत्रीव त्रिचतुरपदा गण्यसे पादुके त्वम् गायत्रीव त्रिचतुरपदा गण्यसे पादुके त्वम् ಇನ್ನು 5 ಶ್ಲೋಕಗಳಿದೆ. ಈ ಪದ್ಧತಿ ಸಂಚಾರ ಪದ್ಧತಿ ಮುಗಿಯೋಕೆ ಬಹಳ ಮುಖ್ಯವಾದಂತಹ ಸಂದೇಶ ಈ 315ನೇ ಶ್ಲೋಕದಲ್ಲಿ ಏನು ಅಂತಂದ್ರೆ, ಉಪನಯನ ಆದ್ಮೇಲೆ ಸಮಾಶ್ರಯಣ ಕನ್ಯೆಯರಿಗೆ ಮಾಡಬಹುದು ಅಥವಾ ವಿವಾಹ ಆದ್ಮೇಲೆ ಶ್ರೇಯಸ್ಸು. ಯಾಕೆ ಅಂತಂದ್ರೆ ಮದುವೆ ಆದ್ಮೇಲೆ ಅವರು ಪ್ರತಿ ಒಂದು ಮಠ ಇವ್ರದೊಂದಾಗತ್ತೆ ಅಂತ ವ್ಯತ್ಯಾಸ ಏನಿಲ್ಲ. ಪರಕಾಲ್ ಮಠ, ಹುಬ್ಬಲ ಮಠ, ಆಂಡವನ್ನು, ರಂಗಪ್ರಿಯರು ಎಲ್ಲದರಲ್ಲೂ ಕೂಡ ಒಂದೇನೆ ಯೂನಿಫಾರ್ಮ್. ಈವನ್ ತೆಂಗಲೆ ಸಂಪ್ರದಾಯಕ್ಕೂ ಅಷ್ಟೇ ಸಮಾಶ್ರಯಣ, ಸಮ್ಯಕ್ ಆಶ್ರಯಣ ಮಾಡಿಸ್ಕೊಂಡ್ರೆ ಯೋಗ್ಯತೆ ಭಗವಂತನಿಗೆ ಆರಾಧನೆ ಮಾಡೋಕೆ, ಭಗವಂತನಿಗೆ ನಿವೇದನಕ್ಕೆ ಇಡೋಕೆ, ಅಡಿಗೆ ಮಾಡೋದಕ್ಕೆ, ಇದಕ್ಕೆಲ್ಲ ಯೋಗ್ಯತೆ ಇರುವಂತ. ಆಮೇಲೆ ಈ ಸಮಾಶ್ರಯಣ ಆದ್ಮೇಲೆ ಏನಾಗ್ಬೇಕು ಅದು ಬರ್ತಾ ಇದೆ ಇಲ್ಲಿ. ಏನು ಅಂತಂದ್ರೆ, ನಾವು ಸಾಮಾನ್ಯವಾಗಿ ನಾವು ಯಾರ ಹತ್ರ ಆಚಾರ್ಯರ ಹತ್ರ ಸಮಾಶ್ರಯಣ ಮಾಡಿಸ್ಕೊಂಡಿದ್ದೀವೋ, ಪ್ರಪತ್ತಿ ಮಾಡಿಸ್ಕೊಳ್ತೀವೋ, ಅವರ ತಿರುವಡಿ ತಂದು ತಲೆ ಮೇಲೆ ಇಟ್ಕೊಂಡು ದಿವಸಾಲು ಜಪವನ್ನು ಮಾಡೋದು. ಮೊದಲು ಆಚಾರ್ಯ ಪರಂಪರೆಯನ್ನ ವಂದಿಸಿ ಆಮೇಲೆ ಮಾಡುವಂತದ್ದು. ಅದು ಮರದ ಪಾದುಕೆಗಳನ್ನೇ ಅವರು ಕೊಟ್ರೆ ಅವರು ಶುದ್ಧ ಮಾಡಿ ಅದನ್ನು ಕೊಡ್ತಾರೆ. ವಸ್ತ್ರದಿಂದ ಅದನ್ನ ತಗೊಂಡ್ ಬರೋದು. ಇಲ್ದಿದ್ರೆ ಸಿಲ್ಕ್ ಬಟ್ಟೆ ಮೇಲೆ ಅವರು ಕಾಲಿನ ಇಂಪ್ರೆಷನ್ ಇದ್ ಮಾಡಿ ಕೊಡ್ತಾರೆ. ಅದನ್ನಾದ್ರೂ ತಲೆ ಮೇಲೆ ಇಟ್ಕೊಂಡು ಗುರು ಪಾದುಕೆ, ಇಟ್ ರೆಪ್ರೆಸೆಂಟ್ಸ್ ದಿ ಪಾದುಕೆ, ಅದನ್ನು ಮಾಡಬೇಕು. ಇದು ಸಂಪ್ರದಾಯದಲ್ಲಿ ಸಾಮಾನ್ಯವಾಗಿ ಎಲ್ಲ ಪುರುಷರಾಗ್ಲಿ ಸ್ತ್ರೀಯರು ಅಷ್ಟೇ ಸ್ಮಾರ್ತಾಚಮನ ಮಾಡಿಬಿಟ್ಟು ಇದನ್ನ ಸ್ನಾನ ಆದ್ಮೇಲೆ ಇದನ್ನ ಮಾಡ್ಕೊಂಡು ತಲೆ ಮೇಲೆ ಆ ಪಾದುಕೆ ಅದರದನ್ನ ಧರಿಸಿ ಆಮೇಲೆ ಜಪಗಳನ್ನು ಮಾಡಬೇಕು. ಇದೆಲ್ಲ ಸಂದೇಶ ಈ 315ನೇ ಶ್ಲೋಕದಲ್ಲಿ. ಭವತೀಂ ಪರಸ್ಯ ಪುರುಷಸ್ಯ ರಂಗಿಣಃ भवतीं परस्य पुरुषस्य रङ्गिणः भवतीं परस्य पुरुषस्य रङ्गिणः इमानमेव मणिपादुमन्महे महिमानमेव मणिपादुमन्महे महिमानमेव मणिपादुमन्महे कथमन्यथा स्वमहिम प्रतिष्ठितः कथमन्यथा स्वमहिम प्रतिष्ठितः कथमन्यथा स्वमहिम प्रतिष्ठितः प्रतिष्ठति त्वयि पदात् पदं प्रभुः प्रतिष्ठति त्वयि पदात् पदं प्रभुः प्रतिष्ठति त्वयि पदात् पदं प्रभुः तिथिरष्टमी यदवतार वैभवात् तिथिरष्टमी यदवतार वैभवात् तिथिरष्टमी यदवतार वैभवात् प्रथमा तिथिस्त्रिगताम् अजायत प्रथमा तिथिस्त्रिजगतामजायत प्रथमा तिथिस्त्रिजगतामजायत मणिपादुके तमुपनीय वीथिकासु मणिपादुके त्वमुपनीय वीथिकासु मणिपादुके तमुपनीय वीथिकासु अतिथि करोषि तदनन्यचक्षुषाम् अतिथि करोषि तदनन्यचक्षुषाम्
अतिथीकरोषि तदनन्यचक्षुषा अपार प्रख्यातेरशरण शरण्यत्वयशसा अपार प्रख्यातेरसरण शरण्यत्वयशसा अपार प्रख्यातेरशरणशरण्यत्वयशसा ननु त्वं रङ्गेन्दोश्चरणकमलस्यापि शरणम् ननु त्वं रङ्गेन्दोश्चरणकमलस्यापि शरणम् ननु त्वं रङ्गेन्दोश्चरणकमलस्यापि शरणम् ययोलभ्यः पङ्गुः प्रभृतिभिरसौ रङ्गनगर यया लभ्यः पङ्गु प्रभृतिभिरसौ रङ्गनगर यया लभ्यः पङ्गुः प्रभृतिभिरसौ रङ्गनगर प्रतोळीपर्यन्ते निधिरनघवाचां निरवधिः रतोळी पर्यन्ते निधिरनगवाचां निरवधिः रतोली पर्यन्ते निधिरनघवाचां निरवधिः तत्तद्वासगृहाङ्गणप्रणयिनः श्रीरङ्गशृङ्गारिणः तत्तद्वासगृहाङ्गणप्रणयिनः श्रीरङ्गशृङ्गारिणः तत्तद्वासगृहाङ्गणप्रणयिनः श्रीरङ्गशृङ्गारिणः वाल्लभ्यादविभक्तमन्दरगतिस्त्वं मे गतिः पादुके वाल्लभ्यादविभक्तमन्तरगतिस्त्वं मे गतिः पादुके वाल्लभ्यादविभक्तमन्तरगतिस्त्वं मे गतिः पादुके लीलापङ्कजहल्लकोत्पलगलन्माध्वीकसेकोत्थिता माद्वीकसेकोत्थिता लीलापङ्कजहल्लकोत्पलगलन्माध्वीकसेकोत्थिता यत्रामोदविकल्पना विवृणते शुद्धान्तभारक्रमम् यत्रामोदविकल्पना विवृणुते शुद्धां तवारक्रमम् यत्रामोदविकल्पना विवृणुते शुद्धान्तवारक्रमम् सम्भवतु पादरक्षे सत्यसुपर्णादिरौपवाह्यगणः सम्भवतु पादरक्षे सत्य सुपर्णादिरौपवाह्यगणः सम्भवतु पादरक्षे सत्यसुपर्णादिरौपवाह्यगणः यात्रासुरङ्गभर्तुः प्रथमस्परिस्पन्दकारणम् भवति यात्रासुरङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति यात्रासुरङ्गभर्तुः प्रथमपरिस्पन्दकारणम् भवति इति सञ्चारपद्धतिः श्रीरङ्गनाथ दिव्यमणि चरणारविन्द्यो समर्पयामि श्रीरङ्गनाथ दिव्यमणिपादुकाभ्यां नमः कवितार्किकसिंहाय कल्याणगुणशालिने गुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः नमः वादिद्विवजरो वङ्गपञ्चान्नपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि श्रीमते निगमान्तमहादेशिकाय नमः सर्वं श्रीवासुदेवार्पणमस्तु।